शुक्लांबरधरं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णु भवभयहरं सर्वलोकैकनाथम्। श्रीगणेशाय नमः। यस्य स्मरणमात्रेण जन्म संसारबन्धनात् विमुच्यते नमस्तस्मै विष्णवे प्रभविष्णवे। नमस्तमस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे। वैशम्पायन उवाच श्रुत्वा धर्मान् शेषेण पावनानि च सर्वशः युधिष्ठिरश्शान्तनवं पुनरेवाभ्यभाषतः। युधिष्ठिर उवाच किमेकं दैवतं लोके किं वाप्येकं परायणं सुवन्तं कर्मचन्तं प्राप्नुर्मानवाशुभम्। को धर्म सर्वधर्माणां भवतः परमो मतः किं जपन्मुच्यते जन्तुर्जन्म संसारबन्धनात्। भीष्म उवाच जगत्प्रभु देवदेवमनन्तं पुरुषोत्तमं स्तुवन्नाम सहस्रेण पुरुषः सततोऽसितः। तमेव चार्चय नित्यं भक्त्या पुरुषमव्ययम् ध्यायन् स्तुवन्नमचं च यजमानस्तमेव च। अनादिनिधनं विष्णुं सर्वलोकमहेश्वरं लोकाध्यक्षं स्तुवन् नित्यं सर्वदुःखातिगो भवेत्। ब्रह्मण्यं सर्वधर्मज्ञं लोकानां कीर्तिवर्धनं लोकनाथं महद्भूतं सर्वभूतभवोद्भवम्। एष मे सर्वधर्माणां धर्माधिगतमो मतः यद्भक्त्या पुण्डरीकाक्षस्तवेरचेन्नरः सदा। परमं यो महत्तेज परमं यो महत्तपः परमं यो महद्ब्रह्म परमं यः परायणम्। पवित्राणां पवित्रं यो मङ्गलानां च मङ्गलम् दैवतं देवतानां च भूतानायो व्ययं पिता। यतः सर्वाणि भूतानि भवन्त्यादियुगागमे यस्मिन् च प्रलयं यान्ति पुनरेव विवक्षये। तस्य लोकप्रधानस्य जगन्नाथस्य भूपते विष्णोः नाम सहस्रं मे शृणु पापभयापहम्। यानि नामानि गौणानि विख्यातानि महात्मनः ऋषिभिः परिगीतानि तानि वक्ष्यामि भूतये। ॐ विश्वचत्वारो भूतभव्यभवत्प्रभु भूतभूतभूतभावो भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमा गतिः। अव्ययः पुरुषः साक्षी क्षेत्रज्ञोऽक्षर एव च योगो योगविदां नेता प्रधानः पुरुषेश्वरः। नारसिंहो बहुः श्रीमान् केशवः पुरुषोत्तमः सर्वशर्वशिवस्थाणुर्भूताधिदैर्व्ययः सम्भवो भावनो भर्ता प्रभवः प्रभुरीश्वरः। स्वयंभू शम्भुरादित्य पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः। अप्रमेयो ऋषिकेश पद्मनाभो मरप्रभुः विश्वकर्मा मनुस्पष्टा स्तविष्टस्तविरो ध्रुवः। अग्राह्य शाश्वतः कृष्णो लोहिताक्ष प्रतर्गणः प्रभुश्रीकुब्धाम पवित्रं मङ्गलं परम्। ईशान प्राणद प्राणो ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः। ईश्वरो विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तमो दुरादर्श कृतज्ञ कृतिरात्मवान्। सुरेश शरणं शर्म विश्वरेता प्रजाभवः। अहं संवत्सरो व्याल प्रत्ययः सर्वदर्शनः अजः सर्वेश्वर सिद्ध सिद्धि सर्वादिरच्युतः। वृषाकपिमेयात्मा सर्वयोगविनिश्रुतः वसुर्वसुमना सत्य समात्मा संवितः समः। अमोघ पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रुर्विश्वयोनिः शुचिश्रवः। अमृत शाश्वतस्थाणुर्वरारोहो महातपः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः।
वेदो वेदमिदं व्यङ्गो वेदाङ्गो वेदवित्कविः लोकादक्ष सुरादक्षो धर्मादक्ष कृताकृतः चतुरात्मा चतुर्व्यूह चतुर्दृष्टः चतुर्भुजः राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसु उपेन्द्रो वामन प्रांशुरमोघ शुचिर्वृजितः अतीन्द्रसंग्रह सर्गो धृतात्मा नियमो यमः वेदो वैद्य सदा योगी विरहा माधवो मधु अतीन्द्रियो महामायो महत्स्वाहो महाबलः महारुद्धिर् महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देश्यो वपुः श्रीमान् मल्यात्मा महादिदृक् महेश्वासो महिर्भर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दा गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभस्तुतपा पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक्सिंह सन्धाता सन्धिमान्थिरः अजो दुर्मशरणः शास्ता विशुतात्मा सुरारिः गुरुर्गुरुतमो धाम सत्य सत्य पराक्रमः निविशो निविशस्रग्नि वाचस्पतिर्दारिः अग्रणी ब्राह्मणी श्रीमान्यो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्ष सहस्रपात् आवर्तनो निवृत्तात्मा संवृत्त सप्रमर्दनः अहं संवर्तको वह्निर्नीलो धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वगुरु विश्वभुग्विभुः सत्कर्ता सत्कृतः साधुर्जगु नारायणो नरः असंख्येयो प्रमेयात्मा विशिष्ट शिष्ट कृच्छ्रुचि सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः वृषाही वृषभो विष्णु वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्त श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूप शिपिविष्ट प्रकाशनः ओजस्तेजो द्युतिधरः प्रकाशात्मा प्रतापनः रुद्धस्पष्टाक्षरो मन्त्रश्चन्द्रांशुभास्करद्युतिः अमृताशुभो भानु शशबिन्दुः सुरेश्वरः औषधं जगतः सेतु सत्यधर्म पराक्रमः भूतभव्य भवन्नाथ पवनौ पावनो नरः कामः कामकृत्कान्त कामः कामप्रदः प्रभुः युगादि कृतयुगावर्तो नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजदनन्तजे इष्टो विशिष्टशिष्टेश शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युत प्रथित प्राण प्राणदो वासवानुजः अपान्निधरधिष्ठानम् प्रमत्त प्रतिष्ठितः स्कन्दः स्कन्दधरो धुर्यो वरदो वायुवाहनः वासुदेवो बृहद्भानुरारिदेव पुरन्दरः अशोकस्तारणस्तार शूरशौर्यजनेश्वरः अनुकूलशतावर्त पद्मी पद्मनिभेक्षणः पद्मनाभो लिङ्गाक्ष पद्मगर्भः शरीरकृत् महावीर्योद्धात्मा महाक्षो गरुडध्वजः अतुलशर्भो भीम समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् संविधिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सः महीधरो महाभागो वेगवान् मिताशनः उद्धवक्षोभणो देव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहा व्यवसायो व्यवस्थान संस्थान स्थानदो ध्रुवः परर्धि परमस्पष्ट स्तुष्ट पुष्ट शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरशक्तिमतां श्रेष्ठो धर्मो धर्मविदुत्तमः वैकुण्ठ पुरुष प्राण प्राणद प्रणव पृथुः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुर्दोषजः ऋतुसुदर्शन काल परमेष्टि परिग्रह उग्र संवत्सरो दक्षो विश्रामो विश्वदक्षिणः विस्तारस्तावरस्थाणु प्रमाणं बीजमव्ययम्
अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्गृण्यस्तविष्ट भूधर्मयूपो महामखः नक्षत्रदेवी नक्षत्री क्षमक्षामः समीहनः यज्ञयजो महेजश्च क्रतुः सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुरः सुमुखः सूक्ष्म सुघोष सुखदः सुहृत मनोहरो जितक्रोधो वीरबाहुर्विदारणः स्वापनः स्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मकुद्धर्मी सदक्षरमक्षरम् अविज्ञाता सहस्रांशुविधाता कृतलक्षणः गवस्तनेमि सत्त्वस्थ सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्प्रोक्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरिदक्षिणः सोमपो मृतपः सोम पुरुजित् पुरुषोत्तमः विजयो जयसत्यसन्तो दाशार्य सात्वतां पतिः जीवो विनयता साक्षी मुकुन्दो मितविक्रमः अम्भो निजरङ्गात्मा महोदधिशयोऽन्तकः अजो महायस्साभाव्यो जितामित्रप्रमोदनः आनन्दो नन्दनो नन्द सत्यधर्म त्रिविक्रमः महर्षि कपिलाचार्य कृतज्ञो मेदिनीपतिः त्रिपदश्रीदशाध्यक्षो महाशृङ्ग कृतान्तकृत् महावराहो गोविन्द सुषेण कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तचक्र गदाधरः वेदास्माङ्गोजितः कृष्णो दृढसङ्कर्षणोच्युतः वर्णो वारुणो वृक्ष पुष्कराक्षो महामनः भगवान् भगवानन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्य सहिष्णुर्गतिसत्तमः सुधन्वाखण्डपरशुर्दारुणो द्रविणप्रदः दिविस्तु सर्वद्रव्यासो वाचस्पतिर्योनिजः त्रिसामा सामगः साम निर्वाण भेषजद्विष सन्न्यासकृच्छमः शान्तो निष्ठा शान्तिपरायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोलितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिर्वर्ली निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवास श्रीपति श्रीमताम्बरः श्रीय श्रीश श्रीनिवास श्रीनिधि श्रीविभावनः श्रीधर श्रीकर श्रेय श्रीमान् लोकत्रयाश्रयः स्वक्ष स्वङ्ग शतानन्दो नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा संकीर्ति छिन्न संशयः उदीर्णः सर्वतः शतशुरनीश शाश्वतस्थिरः भूषयो भूषणो भूति विशोक शोकनाशनः अर्चिष्मानर्चितः कुम्भो विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरतः प्रद्युम्नो मितविक्रमः कालनेमिः वीर शौरी शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेश केशव केशिहा हरिः कामदेव कामपाल कामिकान्त कृतागमः अनिर्देश विष्णुर्गरुडः ब्रह्मण्यो ब्रह्मगुः ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मद्यो ब्राह्मणप्रियः महाकर्मो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्य स्तव्यप्रिय स्तोत्र स्तुति स्तोतारणप्रियः पूर्ण पूरयिता पुण्य पुण्यकीर्तिर्नामयः मनोजवस्तिर्धरो वसुरेता वसुप्रदः वसुप्रदो वासुदेवो वसुर्वसुमनाहविः सद्गति सत्कृति सत्ता सद्बुद्धि सत्परायणः शूरसेनो यदुश्रेष्ठ सन्निवास सुयामुनः भूतावासो वासुदेव सर्वासु निलयो नलः दर्पः दर्पदो दृप्तो दुर्धरोथा पराजितः विश्वमूर्तिर्महामूर्तिर्दिक्तमूर्तिर्मूर्तिमान् अनेकमूर्तिर्व्यक्तं शतमूर्ति शताननः एकोनैकः सवक्तः किं यत्पदं मनोत्तमम्
लोकबन्धुर्लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वराङ्गश्चन्दनाङ्गदी विरला विषमशून्यो धृताशीलश्चलश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्य सत्यमेधा धराधरः तेजो वृषा द्युतिधरः सर्वशस्त्राम्बरः रग्रहो निग्रहो व्यग्रो नैकशृङ्गो गदाग्रजः चतुर्मूर्तिश्चतुर्बाहुश्चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद विवेकपात् समावर्तो निवृतात्मा दुर्जयो दुरतिक्रमः दुर्लभो दुर्गमो दुर्गो दुराभासो दुरारिः शुभांगो लोकसारंग सुतन्तुस्तिन्दुविर्धनः इन्द्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्धवः सुन्दरः सुन्दो रत्नाभः सुलोचनः अर्को वाजसनः शृङ्गी जयन्तः सर्वविजयी सुवर्णबिन्दुरक्षोभ्यः सर्वभागेश्वरेश्वरः महारुद्रो महागर्तो महाभूतो महानिधिः कुमुद कुन्दर कुन्द पर्जन्य पावनो निलः अमृताशुमृत प्रभु सर्वज्ञ सर्वतोमुखः सुलभः सुव्रत सिद्ध शत्रुजित् शत्रुतापनः जयगोधोन्मरो अश्वस्थ चाणुराग्रविशूदनः सहस्राक्षी सप्तजिह्व सप्तैधा सप्तवाहनः अमूर्तिर्नभो चिन्त्यो भयनाशनः अणुर्बहुत्कुशस्थूलो गुणधृन्निर्गुणो महान् अधृतस्वधृतस्वास्य प्राग्वंशो वंशवर्धनः भारभृत्कथितो योगी योगिशः सर्वकामदः आश्रमश्रमणक्षाम सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयितादमः अपराजितः सर्वसमो नियन्ता नियमो यमः सर्ववांसात्मिकः सत्य सत्यधर्मपरायणः अभिप्राय प्रियकृतीति वदनः विहाय सगतिर्ज्योति सुरुचिर्भृद्भुग्विभुः रविर्विरोचनः सूर्य सवितारविरोचनः अनन्तो भूतभुग्भोक्ता सुखदो नैकजोग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनातनतमः कपिलः कपिलव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः अरौद्र कुण्डली चक्री विक्रम्यूर्जितशासनः शब्दातिगः शब्दसः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणक्षमिणाम्बरः विद्वत्तमो वीरभय पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृत्या पुण्यो दुष्स्वप्ननाशनः वीरहारक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्रीजितमन्युर्भयापः चतुरस्थो गभीरात्मा विदिशो व्यादिशो दिशः अनादिभूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गतः जननो जनजन्मादिमो भीमपराक्रमः आधारनिलयो धाता पुष्पहास प्रजागरः उर्वरः सत्पथाचार प्राणद प्रणवप्रणः प्रमाणं प्राणनिलय प्राणभृत् प्राणजीवनः तत्त्वविवेकात्मा जन्म मृत्यु जरातिगः भूर्वस्वस्तरुस्तार सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञार्गो यज्ञवाहनः यज्ञभृद्यज्ञकृद्यज्ञि यज्ञभुग्यज्ञसाधनः यज्ञान्तर्यज्ञमन्नाद एव च आत्मयोनि स्वयं जातो वैखानः सामगायनः देवकीनन्दन स्रष्टा शिरिषपापनाशनः शङ्खपुर्नन्दकी चक्री शालं गद्वा गदाधरः रथाङ्गपाणिरः शोभ्य सर्वप्र